नमस्कारः ईपीजी पाठशालायां स्याम भवतां सर्वेषां स्वागतम्। अहमस्मि डॉक्टर देशबंधु, आगरा नगरस्थ डॉक्टर भीमराव अंबेडकर विश्वविद्यालयस्य संस्कृत विभागे सहायकाचार्य रूपेण कार्यं करोमि। अद्य ज्योतिषशास्त्रस्य होरास्कन्धान्तर्गतं लघु जातकांतर्गतं ग्रहमैत्री विषयम् अधिकृत्य व्याख्यानं करोमि। पाठ्यांशे अस्मिन् सत्योक्तं मित्रामित्रं यवनोक्तं ग्रहाणां मित्रामित्रं ग्रहाणां नैसर्गिकी मैत्री ग्रहाणां तात्कालिकी मैत्री ग्रहाणां पंचधा मैत्री च मया निरूप्यते। सूर्य चंद्र भौम बुध गुरु शुक्र शनीनाम ग्रहाणाम पारस्परिकी मित्रतादिरुच्यते। लोके यथा प्रत्येकं मनुष्यस्य कानिचित् मित्राणि केचन च शत्रवः भवन्ति, केश्चन सह तस्य मध्यम संबंधो भवति। तथैव सूर्यादीनां ग्रहाणामपि पारस्परिकी मित्रता शत्रुता उदासीनता च विद्यते। ग्रहाणां मैत्री विषये ज्योतिषशास्त्रस्य आचार्याणां प्रायः मतैक्यं वर्तते। सर्वे आचार्यः सत्याचार्यस्य मतमङ्गीकुर्वन्ति, परञ्च यवनाचार्यस्य मतं भिन्नं वर्तते। तद्यथा मित्रान्यार्का जीवो ज्ञगुरु ज्ञसितो विभास्करा विकुजाः विन्द्वर्का विकुजरविन्दवश्च केषाञ्चिदरयो अन्ये। यवनाचार्यस्य मतमिदं यत् सूर्यस्य मित्रं बृहस्पति, शेषः चंद्र भौम बुध शुक्र शनियश्च शत्रवाः। चंद्रस्य मित्रे गुरुबुधो, शेषाः सूर्य भौम शुक्र शनियश्च शत्रवाः। भौमस्य मित्रे बुध शुक्रो, शेषाः सूर्य चंद्र गुरु शनियश्च शत्रवाः। बुधस्य रविं विहाय ग्रह सर्वे ग्रह मित्राणि, सूर्य एव बुधस्य शत्रुः। जीवस्य भौमं विहाय सर्वे ग्रह मित्राणि, केवलं भौम एव जीवस्य शत्रुः। शुक्रस्य भौम बुध गुरु शनियश्च मित्राणि, रविचंद्रो शुक्रस्य शत्रु। शनेः बुध गुरु शुक्राश्च मित्राणि, रविचंद्र भौमाश्च शत्रवः वर्तन्ते। यवनाचार्यस्य मतमिदं यत् ग्रहाणां पारस्परिकः कदापि समभावो न भवति, तेषां पारस्परिकः मित्रसंबंधो भवति, शत्रुसंबंधो वा भवति। तन्मते लोके अपि मनुष्याणां मित्राणि अथ च शत्रवः एव भवन्ति। अतः यवनाचार्येण अपि ग्रहाणां पारस्परिकाणि मित्राणि शत्रवश्च वर्णितः, न तु तं तं ग्रहं प्रति समभावशालिनः ग्रहा उक्ताः। चक्रेण अनेनपि यवनोक्तं मित्रामित्रं ज्ञायते। यवनाचार्यस्य मतमिदं प्रचलितं नास्ति, इदानीं सत्याचार्यस्य मतं प्रस्तूयते। ग्रहाणां सत्योक्तानि मित्रामित्राणि, ग्रहाणां मित्रामित्रसंबंधस्य विषये सत्याचार्यस्य मतमेव सर्वमान्यं वर्तते। तदनुसारं ग्रहाणां मैत्री द्विविधा, नैसर्गिकी मैत्री तात्कालिकी मैत्री च। द्वयोः सम्मेलनेन पंचधा मैत्री चक्रं निर्मीयते। सर्वप्रथमं नैसर्गिकी मैत्री वर्ण्यते। ग्रहाणां नैसर्गिकी मैत्री, लोके यथा मनुष्यानां नैसर्गिकानि मित्रामित्राणि भवन्ति, तथैव ग्रहाणामपि मित्रामित्राणि भवन्ति।
नैसर्गिकं मित्रं नाम स्वाभाविकं मित्रं यथा माता अस्माकं नैसर्गिकं मित्रं पिता च अस्माकं नैसर्गिकं मित्रं पुनश्च गुरुरपि अस्माकं नैसर्गिकं मित्रं भवति अस्माकं केचन संबंधिनः मित्राणि च एतादृशानि भवन्ति ये कदापि अस्माकं अहितं न कामयन्ते ते सर्वे अस्माकं नैसर्गिकानि मित्राणि भवन्ति ये कारणं विनापि अस्मभ्यं हितं इच्छन्ति ते सर्वे अस्माकं नैसर्गिकानि मित्राणि भवन्ति ये अकारणेन अस्मभ्यं अहितं इच्छन्ति ते सर्वे अस्माकं नैसर्गिकाः शत्रवश्च भवन्ति केचन जनाः लोके एतादृशा अपि भवन्ति ते न तु अस्माकं मित्राणि भवन्ति न एव अस्माकं शत्रवाः भवन्ति ते अस्मान् प्रति समभाविनाः भवन्ति ते तटस्थरूपेण अस्माभिः सह आचरन्ति ग्रहाणामपि तथैव नैसर्गिकाणि मित्राणि नैसर्गिकाश्च शत्रवाः नैसर्गिकाः समभाविनश्च ग्रहाः भवन्ति तदनुसारं सूर्यस्य चन्द्रभौमगुरवश्च नैसर्गिकाणि मित्राणि बुधाः समः शनिशुक्रो शत्रू भवतः चन्द्रस्य रविबुधो मित्रे अवशिष्टाः समाः भवन्ति चन्द्रस्य एकः अपि शत्रुः नास्ति भौमस्य शुक्रशनि समो बुधः शत्रुः गुरुचन्द्रसूर्याः मित्राणि भवन्ति बुधस्य रविशुक्रो मित्रे चन्द्रः शत्रुः रविभौमगुरवश्च मित्राणि भवन्ति जीवस्य बुधशुक्रो शत्रु शनिसमाः अवशिष्टाः रविभौमगुरवश्च मित्राणि भवन्ति शुक्रस्य बुधशनि मित्रे भौमजीवो समो रविचन्द्रो शत्रु कथितो शनेः शुक्रबुधो मित्रे कुजजीवो समो सूर्यचन्द्रो शत्रु भवतः तद्यथा शत्रु मन्दसितो समश्च शशिजो मित्राणि शेषारवेः तीक्ष्णांशुरहिमरश्मिजश्च सुहृदो शेषाः समाः शीतगोः जीवेन्दूषणकराः कुजस्य सुहृदो ग्योरिः सितार्की समो मित्रे सूर्यसितो बुधस्य हिमगुः शत्रुः समाश्चापरे सूरेः सौम्यसितावरीरविसुतो मध्योपरे त्वन्यथा सौम्यार्की सुहृदो समो कुजगुरु शुक्रस्य शेषावरी शुक्रज्ञो सुहृदो समः सुरगुरुः सौरेस्तथान्येयस्य तत्काले च दशाय बन्धुसहज स्वान्तेषु मित्रं स्थिताः एवं सत्याचार्येण नैसर्गिकाणि मित्राणि नैसर्गिकाः समाः नैसर्गिकाः शत्रवश्च वर्णिताः केचन ग्रहा एतादृशा अपि सन्ति येषां परस्परं मैत्रीभावा शत्रुभावो वा नास्ति केचन ग्रहा एतादृशाः सन्ति येषां परस्परं मैत्रीभावः शत्रुभावो वा विद्यते यथा शनिसूर्ययोः शत्रुता प्रसिद्धा रविशुक्रयोरपि पारस्परिकी शत्रुता वर्तते एवमेव केचन ग्रहा नैसर्गिकरूपेणेव पारस्परिकाणि मित्राणि यथा रविकुजजीवाः पारस्परिकाणि मित्राणि सन्ति कदाचित् एवमपि भवति यत् मैत्री द्विपक्षीया न भवति एकपक्षीया एव भवति भौमचन्द्रयोः जीवचन्द्रयोश्च मैत्री एकपक्षीया वर्तते भौमजीवो चन्द्रं प्रति मैत्रीभावयुक्तो परञ्च चन्द्राः भौमजीवो प्रति
समभावयुक्ताः वर्तते। रविचन्द्रयोस्तु पारस्परिकी मैत्री प्रसिद्धा, एकपक्षीया मैत्री रविबुधयोरपि वर्तते। सूर्यः बुधस्य मित्रं, परञ्च बुधाः सूर्यं प्रति समभावशाली वर्तते। एवमेव बुधाः शने मित्रं, परञ्च शनिः बुधं प्रति समभावशाली वर्तते। केषाञ्चन ग्रहाणां पारस्परिकाः समभावाः विद्यते, यथा शुक्रभौमयोः पारस्परिकाः समभावाः विद्यते। एवमेव शनिजीवयोरपि पारस्परिकाः समभावाः विद्यते, यथा मैत्री एकपक्षीया तथैव शत्रुता अपि एकपक्षीया भवति। ग्रहाणां नैसर्गिकी मैत्री चक्रेणनेनापि ज्ञायते। ज्योतिषशास्त्रस्य प्रायशः सर्वे आचार्याः सत्याचार्योक्तं ग्रहमैत्रीचक्रं स्वीकुर्वन्ति। बृहज्जातके वराहमिहिराचार्येण सत्याचार्यस्य मतमिदं प्रदत्तम्। एतन्मतानुसारं मैत्रीचक्रस्य निर्माणं सत्याचार्येणेव कृतं। मतमिदं वर्तते, सत्योक्ते सुहृदस्त्रिकोणे भवनात् स्वात् स्वान्त्याधीरधर्मपाः, स्वोच्चायुः सुखपा स्वलक्षणविधेर्नान्ये विरोधादिति। होराशास्त्रे सूर्यादीनां ग्रहाणां मूलत्रिकोणस्थानानि कथितानि, तद्यथा सिंहोः वृषः प्रथमषष्ठह्यङ्गतोली, कुम्भास्त्रिकोणभवनानि भवन्ति सूर्यात्, स्वत्रिकोणभवनात् द्वितीयस्थानाधिपाः, द्वादशस्थानाधिपाः, पञ्चमस्थानाधिपाः, नवमाधिपाः, अष्टमस्थानाधिपाः, चतुर्थस्थानाधिपाः, प्राकृतग्रहस्य उच्चस्थानस्य स्वामी, ग्रहस्य मित्राणि भवन्ति। अन्यास्थानाधिपाः ये ग्रहा, ते ग्रहस्य मित्राणि न भवन्ति। केचन ग्रहा द्विराश्याधिपाः सन्ति, उदाहरणं यथा सूर्यस्य मूलत्रिकोणं सिंहः, तस्माद् द्वादशस्थाने कर्कटः, कर्कटस्याधिपतिः चन्द्रः, षश्च चन्द्रः एकराश्याधिपः, तस्मादेव चन्द्रः सूर्यस्य मित्रं। सिंहाच्चतुर्थराशिः वृश्चिकः, नवमो मेषः, त्वयो द्वयोरेव भौमोऽधिपतिः। पुनश्च सूर्यस्य उच्च अपि मेषः, तस्यापि भौमोऽधिपतिः, अत एव भौमः सूर्यस्य मित्रं। सिंहात् पञ्चमष्टमो धन्विमीनो, त्वयोः द्वयोरधिपतिः बृहस्पति, अतः बृहस्पतिरपि सूर्यस्य मित्रं। सिंहात् द्वितीये एकादशो कन्यामिथुनो, त्वयोः स्वामी बुधः, द्वयोः स्थानयोः द्वितीयं स्थानं सुहृदस्थानेषु कथितम्, एकादशस्थानं न कथितम्। पूर्वोक्तेषु सुहृदस्थानेषु बुधस्य एकस्य एव राशेः स्थितिः वर्तते, अतः बुधो रवेर्मध्यमा। सिंहात् षष्ठे स्थाने, सप्तमे स्थाने च मकरकुम्भो स्तः, द्वावेव सुहृदस्थानेषु नोक्तो, अतः द्वयोरधिपति शनिश्चरा सूर्यस्य शत्रुः। एवमेव सिंहाद् दशमे तृतीये च स्थाने वृषतुले, द्वावेव सुहृदस्थानेषु नोक्तो, अतः द्वयोरधिपतिः शुक्रोऽपि सूर्यस्य शत्रुः। चन्द्रस्य मूलत्रिकोणमस्ति वृषः, तस्माच्चतुर्थं स्थानं सिंहस्तस्याधिपः सूर्यः। द्वितीयराशेरभावात् सूर्यः चन्द्रस्य मित्रं, वृषाद्वितीयो मिथुनः, पञ्चमस्थानं कन्या च, द्वयोरधिपतिः बुधः। स्थानद्वयमेव सुहृदस्थानेषु उक्तम्, अतः बुधोऽपि चन्द्रस्य मित्रं। वृषात् सप्तमे द्वादशे च स्थाने वृश्चिकमेषो, एतयोः एकस्य एव द्वादशस्थानस्य परिगणनं सुहृद्भवनेषु कृतम्, अतः
भौमश्चंद्रस्य मध्यमा वृषाद अष्टमे एकादशे च स्थाने धन्विमीनो एतयोरपि केवलम् अष्टमस्थानस्य परिगणनम् सुहृत्स्थानेषु कृतम् अतः एतयोर अधिपतिः बृहस्पति चंद्रस्य मध्यमा वृषात् प्रथमे षष्ठे च स्थाने शुक्रस्य वृषतुले द्वयोरपि स्थानयोः परिगणनम् सुहृत्स्थानेषु न कृतम् परञ्च चंद्रस्य उच्च राशि वृष एव एकस्य राशे सुहृत्स्थानेषु गणना कृता अतः शुक्रः चंद्रस्य मध्यमा वृषान् नवम दशमो मकरकुम्भो वर्तेते तयोः द्वयोः केवलं नवमस्थानस्य परिगणनं कृतम् अपरस्य न कृतम् अतः शनिरपि चंद्रस्य मध्यमा भौमस्य मूलत्रिकोणमस्ति मेषः मेषाच्चतुर्थस्थानस्य अधिपश्चन्द्रः चतुर्थस्थानं सुहृत्स्थानेषु गणितम् अतः चन्द्रो भौमस्य मित्रं मेषात् पञ्चमस्य सिंहस्य अधिपतिः सूर्यः पञ्चमस्थानस्य सुहृत्स्थानेषु गणनात्वात् सूर्योऽपि भौमस्य मित्रं मेषात् तृतीये षष्ठे च स्थाने मिथुनकन्ये द्वयोरपि स्थानयोः गणना सुहृत्स्थानेषु न कृता अतः बुधो भौमस्य शत्रुः मेषात् द्वितीये सप्तमे च स्थाने वृषतुले द्वयोः स्थानयोः केवलं द्वितीये स्थानस्य गणना सुहृत्स्थानेषु कृता अतः शुक्रोऽपि भौमस्य मध्यमा मेषान् नवमद्वादशो धन्विमीनो द्वयोः स्थानयोः गणना सुहृत्स्थानेषु कृता अतः बृहस्पति भौमस्य मित्रं मेषाद्दशमे एकादशे च स्थाने मकरकुम्भो वर्तेते द्वयोरपि स्थानयोः गणनं सुहृत्स्थानेषु न कृतम् परञ्च भौमस्य उच्चराशिः मकर एव अतः मकरस्य सुहृत्स्थानेषु गणना कृता अत एव शनिः भौमस्य मध्यमा बुधस्य मूलत्रिकोणं कन्या तस्माद् द्वादशस्थानस्य सिंहस्य अधिपतिः सूर्यः सूर्यस्य द्वितीयराशेर अभावात् पुनश्च द्वादशस्थानस्य सुहृत्स्थानेषु परिगणनापि कृता अतः सूर्यो अस्ति बुधस्य मित्रं कन्यायाः द्वितीयनवमो तुलावृषभो तयोः द्वयोरपि शुक्रोऽधिपति द्वयोरपि स्थानयोः गणनं सुहृत्स्थानेषु कृतम् अतः शुक्रोऽपि बुधस्य मित्रं कन्याया एकादशस्थानस्य अधिपतिः चन्द्रः एकादशस्थानस्य गणना सुहृत्स्थानेषु न कृता अतः चन्द्रः बुधस्य शत्रुः कन्यायाः तृतीये स्थाने अष्टमे च स्थाने वृश्चिकमेषो तयोः द्वयोरधिपतिः भौमः द्वयोः स्थानयोः केवलम् अष्टमस्थानस्य परिगणनं सुहृत्स्थानेषु कृतम् अतः भौमो बुधस्य मध्यमा कन्यायाश्चतुर्थे सप्तमे च स्थाने धन्विमीनो तयोः द्वयोरधिपति बृहस्पतिः द्वयोः स्थानयोः केवलं चतुर्थस्थानस्य गणना सुहृत्स्थानेषु कृता अतः जीवोऽपि बुधस्य मध्यमा कन्यायाः पञ्चमे षष्ठे च स्थाने मकरकुम्भो द्वयोरधिपति शनिः द्वयोः स्थानयोः केवलं पञ्चमस्थानस्य गणना सुहृत्स्थानेषु कृता अतः शनिरपि बुधस्य मध्यमा जीवस्य मूलत्रिकोणमस्ति धनु तस्माद् अष्टमस्थानस्य कर्कटस्य अधिपश्चन्द्रः चन्द्रस्य द्वितीयराशेरभावात् पुनश्च अष्टमस्थानस्य सुहृत्स्थानेषु गणनात्वात् चन्द्रा बृहस्पतेः मित्रं धनुराशेः नवमस्थानस्य सिंहस्य अधिपतिः सूर्यः
सूर्यस्यापि द्वितीयराशेरभावात् पुनश्च नवमस्थानस्यापि सुहृत्स्थानेषु गणनत्वात् सूर्योऽपि जीवस्य मित्रं धनुराशेः पञ्चमे स्थाने द्वादशे च स्थाने मेषवृश्चिको तयोरधिपतिः भौमः स्थानद्वयमेव सुहृत्स्थानेषु कथितम् अतः भौमोऽपि जीवस्य मित्रं धनुराशेः द्वितीये स्थाने तृतीये च स्थाने मकरकुम्भो द्वयोः स्थानयोः केवलं द्वितीये स्थानस्य गणना सुहृत्स्थानेषु कृता अतः तयोरधिपतिः शनेश्चराः बृहस्पतेः मध्यमा धनुराशेः षष्ठे स्थाने एकादशे च स्थाने वृषतुले स्थानद्वयमेव सुहृत्स्थानेषु नोक्तम् अतः तयोरधिपतिः शुक्राः जीवस्य मित्रं शुक्रस्य मूलत्रिकोणमस्ति तुला तुलायाः नवमे स्थाने द्वादशे च स्थाने मिथुनकन्ये स्थानद्वयमेव सुहृत्स्थानेषु गदितम् अतः तयोरधिपतिः बुधाः शुक्रस्य मित्रं तुलायाश्चतुर्थे पञ्चमे च स्थाने मकरकुम्भो स्थानद्वयमेव सुहृत्स्थानेषु वर्णितम् अतः तयोरधिपतिः शनिः अपि शुक्रस्य मित्रं तुलायाः द्वितीये सप्तमे च स्थाने वृश्चिकमेषो द्वयोः स्थानयोः केवलं द्वितीये स्थानस्य गणना सुहृत्स्थानेषु कृता अतः तयोरधिपतिः भौमः शुक्रस्य मध्यमा तुलायाः तृतीये षष्ठे च स्थाने दन्विमीनो स्थानद्वयमेव सुहृत्स्थानेषु नोक्तं परञ्च शुक्रस्य उच्चराशिः मीनः वर्तते स्व उच्चोऽपि सुहृदा कथिता अतः मीनस्य सुहृत्स्थानेषु गणनत्वात् जीवः शुक्रस्य मध्यमा तुलाया एकादशः सिंहः एकादशस्थानस्य गणना सुहृत्स्थानेषु न कृता अतः सिंहस्य अधिपतिः सूर्या शुक्रस्य शत्रुः तुलायाः दशमः कर्कटः दशमस्थानस्य गणनापि सुहृत्स्थानेषु न कृता अतः कर्कटस्य अधिपतिः चन्द्रोऽपि शुक्रस्य शत्रुः शनेः मूलत्रिकोणमस्ति कुम्भः कुम्भात् पञ्चमे अष्टमे च स्थाने मिथुनकन्ये स्थानद्वयमेव सुहृत्स्थानेषु परिगणितम् अतः तयोरधिपाः बुधाः शनेः मित्रं कुम्भाद् द्वितीये एकादशे च स्थाने धन्विमीनो द्वयोः केवलं द्वितीये स्थानस्य गणना सुहृत्स्थानेषु कृता अतः तयोरधिपति जीवः शनेः मध्यमा कुम्भात् षष्ठे स्थाने कर्कटः षष्ठस्थानस्य गणना सुहृत्स्थानेषु न कृता अत एव चन्द्रः शनेः शत्रुः कुम्भात् सप्तमे स्थाने सिंहः सप्तमस्थानस्य गणना अपि सुहृत्स्थानेषु न कृता अतः सिंहस्य अधिपः सूर्योऽपि शनेः शत्रुः कुम्भात् तृतीये दशमे च स्थाने मेषवृश्चिको स्थानद्वयोः गणना सुहृत्स्थानेषु न कृता अतः तयोरधिपति भौमोऽपि शनेः शत्रुरिति कुम्भात् चतुर्थे स्थाने अष्टमे च स्थाने वृषतुले स्थानद्वयोरपि गणना सुहृत्स्थानेषु कृता अतः तयोरधिपतिः शुक्रः शनेः मित्रम् अनेन प्रकारेण ग्रहाणां नैसर्गिकी मैत्री वर्णिता इदानीं तात्कालिकी मैत्री कथ्यते तात्कालिकी मैत्री ग्रहाणां नैसर्गिकी मैत्री निश्चिता भवति यथा शनि सूर्ययोः शत्रुता नैसर्गिकी वर्तते कुंडल्यां ग्रहाणां स्थितिभेदेन ग्रहाणां नैसर्गिकी मैत्र्यां भेदो न उत्पद्यते नैसर्गिकी मैत्री सर्वेभ्यः सदैकरूपा भवति परञ्च तात्कालिकी मैत्री सदैकरूपा
न भवति। जन्म काल भेदेन ग्रहाणां तात्कालिक मित्रामित्रयोरपि भेदो भवति। अतः तात्कालिकी मैत्री सर्वेभ्यः भिन्ना भिन्ना भवति। तद्यथा तत्काले च दशाय बंधु सहज स्वान्तेषु मित्रं स्थितः। एकादश स्थानम् आयस्थानम्, चतुर्थं स्थानं बन्धुस्थानं, तृतीयं स्थानं सहजस्थानं, द्वितीयं स्थानं स्व इति कथ्यते। अतः दशमे, एकादशे, चतुर्थे, तृतीये, द्वितीये, द्वादशे च स्थाने स्थिता ग्रह मित्राणि उच्यन्ते। इदानीं तात्कालिकाः शत्रवाः कथयन्ते। जन्मकुण्डल्यां कस्मादपि ग्रहात् षष्ट, नवम, पंचम, अष्टम, प्रथमम, सप्तमम च स्थानेषु स्थिता ग्रह पुनश्च कस्यापि ग्रहस्य मूलत्रिकोणराशो स्थिता ग्रह प्राकृतग्रहस्य शत्रुवा इति। तद्यथा मूलत्रिकोण षष्टत्रिकोण निदनेक राशि सप्तमगाः एकैकस्य यथा संभवन्ति तात्कालिका रिपवः। कस्यापि ग्रहस्य मूलत्रिकोणराशो स्थिता ग्रह शत्रवः पुनश्च कस्मादपि ग्रहात् षष्ठे, नवमे, पंचमे, अष्टमे, सप्तमे, प्रथमे च स्थाने स्थिता ग्रह प्राकृतग्रहस्य शत्रवः भवन्ति। तात्कालिक्यां मैत्र्यां मित्राणि रिपवश्च भवन्ति। ग्रहाणां पारस्परिको मध्यमभावो न भवति। ग्रहाणां तात्कालिकी मैत्री चक्रेण अनेनपि ज्ञायते। एतन्मतम् अनुसारं कस्यापि ग्रहस्य मूलत्रिकोणराशो स्थिता ग्रह तस्य ग्रहस्य शत्रवः भवन्ति। परञ्च मतमिदं सर्वमान्यं न वर्तते। अन्येषां मतमनुसारं मूलत्रिकोणस्था ग्रह शत्रुः न भवतीति। तद्यथा दशबन्धवाय सहज स्वान्त्यस्थास्ते परस्परं तत्काले मित्रतां यान्ति ऋपवोऽन्यत्र संस्थिता। कस्यापि मनुष्यस्य जन्मांगे तात्कालिकमित्रामित्रज्ञानाय जन्मांगमिदं प्रस्तूयते। जन्मांगे यस्मिन् सूर्यः पञ्चमभावस्थिता, सूर्यात् एकादशे स्थाने स्थितो शनिभौमो मित्रे, द्वादशे स्थाने स्थितः शुक्रोऽपि मित्रं, सूर्यात् प्रथमे स्थाने, पञ्चमे स्थाने च स्थिताः बुधगुरुसौमाश्च सूर्यस्य ऋपवः। कुण्डल्यामस्यां भौमः तृतीयभावस्थिता, भौमात् द्वितीये, तृतीये च स्थानस्थिताः शुक्र, सूर्य, गुरु, बुधाः भौमस्य मित्राणि। प्रथमे, सप्तमे च स्थाने स्थितो शनिचन्द्रो शत्रु, बुधः कुण्डल्यामस्यां धनुराशो पञ्चमभावस्था, बुधात् एकादशे, द्वादशे च स्थाने स्थिताः शनि, भौम, शुक्राश्च तात्कालिकमित्राणि। प्रथमे, पञ्चमे च स्थाने स्थिताः सूर्य, गुरुचन्द्राश्च शत्रवः। बृहस्पतिः कुण्डल्यामस्यां धनुराशो पञ्चमभावस्था, बृहस्पतेः एकादशे, द्वादशे च स्थाने स्थिताः शनि, भौम, शुक्राश्च तात्कालिकमित्राणि। प्रथमे, पञ्चमे च स्थाने स्थिताः सूर्य, भौम, सोमाश्च तात्कालिकाः शत्रवः। शुक्राः कुण्डल्यामस्यां वृश्चिकराशो चतुर्थभावस्थः, शुक्रात् द्वितीये, एकादशे, द्वादशे च स्थाने स्थिताः सूर्य, गुरु, बुध, शनि, भौमाश्च शुक्रस्य तात्कालिकमित्राणि। पञ्चमे स्थाने स्थिताः चन्द्राः तात्कालिकशत्रु इति। शनिः कुण्डल्यामस्यां तुलाराशो तृतीयभावस्थितः, शनेः द्वितीये, तृतीये च स्थाने स्थिताः शुक्र, सूर्य, गुरु, बुधाश्च शनेः तात्कालिकमित्राणि। सप्तमे स्थाने स्थिताः चन्द्राः शनेः तात्कालिकशत्रु इति। एवं
जन्मांगे अस्मिन् ग्रहाणां तात्कालिकी मैत्री वर्णिता। तात्कालिकी मैत्री चक्रेण अनेनपि ज्ञायते। पंचधा मैत्री विचारः। ग्रहाणां मैत्री द्विविधा, नैसर्गिकी मैत्री तात्कालिकी मैत्री च। द्वयोः का ग्राह्या, यतो हि योग्रह नैसर्गिक्यां मैत्र्यां कस्यापि ग्रहस्य मित्रं स एव ग्रह, तात्कालिक्यां मैत्र्यां तस्य एव ग्रहस्य शत्रु अपि भवितुं शक्यते। अतः द्वयोः कस्य प्रधानत्वं कस्य च गुणत्वं। वराहमिहिराचार्येण स्वकीये लघुजातके अस्याः समस्यायाः निवारणाय पञ्चदा मैत्रीचक्रं प्रदत्तं। तद्यथा मित्रं उदासीनो अरिर्व्याख्याता ये निसर्गभावेन, ते यदि सुहृन् मित्रसमास्तत्कालमुपस्थिताश्चिन्तयाः। नैसर्गिकी मैत्री चक्रमाध्यमेन स्पष्टीकृता। पूर्वोक्तजन्मांगस्य तात्कालिकी मैत्री अपि प्रदत्ता। इदानीम् उभयोः संयोजनेन पञ्चदा मैत्रीचक्रं निर्मीयते। तद्यथा पञ्चदा मैत्रीचक्रे सूर्यादीनां ग्रहाणाम् अधिमित्राणि मित्राणि समाः, शत्रवः अधिशत्रवश्च प्रदत्ताः। यथा नैसर्गिकमैत्रीचक्रे चन्द्रभौमजीवाः सूर्यस्य मित्राणि, तात्कालिकमैत्रीचक्रे चन्द्रजीवो सूर्यस्य शत्रू, भौमः मित्रम्। अतः पञ्चदा मैत्रीचक्रे चन्द्रजीवो सूर्यस्य मध्यमो, भौमः अधिमित्रम्। बुधः नैसर्गिकमैत्रीचक्रे मध्यमा, तात्कालिकमैत्रीचक्रे शत्रुः, अतः पञ्चदा मैत्रीचक्रे अपि शत्रुः। शनिशुक्रो नैसर्गिकमैत्रीचक्रे शत्रुः, तात्कालिकमैत्रीचक्रे च मित्रे, अतः पञ्चदा मैत्रीचक्रे सूर्यस्य मध्यमो। विषयसङ्ग्रह। पाठ्यांशे अस्मिन् ग्रहमैत्री प्रतिपादिता। ग्रहाणां मैत्री विषये मतद्वयं प्रचलितम्। एकं तु यवनाचार्यस्य मतम्, अपरं तु सत्याचार्यस्य मतम्। यवनाचार्यस्य मतम् अनुसारं ग्रहाणां मित्राणि शत्रवश्च भवन्ति। ग्रहाणां पारस्परिकाः मध्यमभावो न भवति। मतमिदं सर्वमान्यं न वर्तते। सत्याचार्यस्य मतमनुसारं ग्रहाणां पारस्परिकं मित्राणि शत्रवः मध्यमाश्च भवन्ति। मतमिदं एव सर्वमान्यं वर्तते। तन्मते ग्रहाणां मैत्री द्विविधा, नैसर्गिकी मैत्री तात्कालिकी मैत्री च। उभयोः संयोजनेन पञ्चदा मैत्री चक्रं निर्मीयते। ग्रहाणां मित्रामित्रयोः ज्ञानं परमावश्यकं वर्तते। यतो हि ग्रहाणां मित्रामित्रयोः ज्ञानं विना कस्यापि ग्रहस्य दशान्तरदशाफलं सम्यक् रूपेण वक्तुं न शक्यते। अतः पाठ्यांशे अस्मिन् ग्रहाणां नैसर्गिकी मैत्री, ग्रहाणां तात्कालिकी मैत्री, ग्रहाणां पञ्चधा मैत्री, सत्योक्ता ग्रहमैत्री, यवनोक्ता च ग्रहमैत्री मया सोदाहरणं सचक्रं च प्रतिपादिता। धन्यवादाः। नमस्कारः।